हरिः ओम् नमो नमः अचाटुचणकः अनन्वयोलङ्कुरुतेऽथवात्मनः अनन्वयोलङ्कुरुतेऽथवात्मनः निरन्वयः सन्नटलः सभुत्सवः निरन्वयः सन्नटलः सभोत्सवः भूते भविष्ये च भवत्यनन्वयः भूते भविष्ये च भवत्यनन्वयः सदाटलः सोटल एव नापरः सदाटलः सोटल एव नापरः द्वितीयं पदीयम् वाचा माचार्यता धन्या वाचा माचार्यता धन्या वक्तृत्व कवितामयी वक्तृत्व कवितामयी जीवन्ती जीवन्त्याशु जीवन्ती जीवन्त्याशु हं होटल सरस्वती हं होटल सरस्वती तृतीयं पद्यं प्रजानुरंजको रामः प्रजानुरंजको रामः प्रजातंत्रानुरंजकः प्रजातंत्रानुरंजकः वाजपेयी यदटलो वाजपेयी यदटलो विहरष्यति मानसे विहरिष्यति मानसे प्रजानुरंजको रामः प्रजातंत्रानुरंजकः वाजपेयी यदटलो विहरिष्यति मानसे नमो नमः।